I am Aditi, studying in second standard in Daffodil School, Tumkur. Today, in front of you, I am going to recite the Sanskrit Shloka Prathama Adhyaya. Atha Prathamodhyayah Arjuna Vishada Yogah Dhritarashtra Uvacha Dharma Kshetre Kuru Kshetre Samaveta Yoyotsavah Mamakaha Pandavaschaiva Himakuruvata Sanjaya Sanjaya Uvacha Drushvatu Pandavanikam Vyudam Durayodhanastadam Acharyam Upasangamya Raja Vachanam Abravit Pashyaitam Pandukutranam आचार्य महतीं चमुं व्योडां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शौरा महेश्वासाः भीमार्जुन समायुधि योदानो विराटश्च कृपश्च समितिं जयः अश्वत्थामा विकर्णश्च सौमदत्तेस्ततैव च अन्ये च बहवः शूराः अदर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषा बलं भीमाभिरक्षितं अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जानयन् हर्ष कुरुरुद्धः पितामहः सिंहनादं विनद्योचैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भेर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्तः सशब्दस्तु मुलोऽभवत् तदाह श्वेतैरयैर्युक्ते महातेस्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रतद्मतौ पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मरुकोदरः अनन्तविजय राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषामणिपुष्पकौ. थैंक यू.